विष्णुनाभिकमलं हिमशैलजातं माहेश्वरार्चनविधावुपयुक्तपद्मम् एतानि धातृकमलानि विकासवन्ति तैः पूजितस्त्वमसि सौम्यवरः प्रसन्नः। आत्मानात्मविचारपर्वणि च लोकाचारचर्चाविधौ धर्माधर्मविचक्षणे च वनिता पावित्र्यनिर्धारणे विद्वद्भिः सह वादसङ्गतिविधौ प्रामाण्यसन्दर्शने प्रत्यक्षं तव वाक्पटुत्वगरिमा वर्ण्यातिशायी प्रभो। यन्नामश्रवणेन्द्रियप्रियकरं यत्स्पर्शनं सौख्यदम् यद्रूपं खलु नेत्रपर्वममलं निर्माल्य गन्धः पुनः घ्राणामोदकरो हि कीर्तनविधिर्जिह्वाफलं देहिनां तच्छ्रीवल्लभदेवपादयुगलं यास्याम भक्त्या सदा। हे दत्तवल्लभ हरेरवताररूप त्वद्दिव्यकान्तिविसरं बहुरत्नकान्तिः सौरिप्रकाश अथवा बडवाग्नितेजः स्याद्वेति शङ्कितवतः किल देववृन्दाः। ताराप्रभानभसि सौरिमयूखकान्तिः भूमौ सुमेरुगिरि मङ्गलपीतवर्णः प्रत्यागताः परिचितिस्तव दिव्यकान्त्या सम्प्रार्थयन्ति भगवन् महिमा विचित्रः। त्वद्दिव्यकान्तिविभवेन नभो हि धूम्रः तारास्फुलिङ्गलघुताम् अनलः कृशश्च तारापधे दिननिशा प्रवरौ गताभौ नैयं गतो गिरिवरः कनकाद्रिवर्यः। श्रीवल्लभोऽवतु समस्तजगत्प्रजालिम् श्रीवल्लभं हि शरणं करवाम भक्त्या श्रीवल्लभेन निहताश्च समस्तपापाः श्रीवल्लभाय च नमांसि शतानि कुर्मः श्रीवल्लभात् जगदिदं स्थिरतां प्रयाति श्रीवल्लभस्य हि वयं खलु दासदासाः श्रीवल्लभे वसति लोक अयं समस्तः श्रीवल्लभेन्द्र कृपया परिपालयास्मान्। श्रीदेवदेव करुणाकर सत्यशीला योगीश मान्त्रिक कुबुद्धिविनाशकारिन् सर्वज्ञ सर्वदिविज प्रतिरूपदेवा श्रीवल्लभेन्द्र भगवन् शरणं व्रजामः। बाधा महाये
गरलप्रविभञ्जकौ च संसारघोर कलिमर्दनशक्तियुक्तौ प्राप्यौ प्रपन्नहृदयैश्च सदा प्रपत्या श्रीवल्लभेन्द्रचरणौ शरणं व्रजामः। मल्लीजपा सरसिजात शिरीषपुष्पैः सौगन्धिकौषधिदलैः कृतमालिकाभिः सद्भक्तचित्तनिचयै परिसेव्यमानौ श्रीवल्लभेन्द्रचरणौ शरणं व्रजामः। श्रीवल्लभेन्द्र मुनिलोकहृदब्ज भृङ्ग संसारमग्नजनतारक सच्चरित्र मायावितुष्टजननाशक कामपाल श्रीवल्लभेन्द्रचरणौ शरणं व्रजामः। शश्वत्प्रसन्नवदनाम्बुज दिव्यकीर्ते औदार्यपूर्ण पवनानल दिव्यशक्ते शान्तस्वरूप नियमान्वित संयमीन्द्र श्रीपादवल्लभ विभो शरणं व्रजामः। पापापनोद दलितोद्धर पुण्यशीला पाहि प्रफुल्ल कमलायत दिव्यनेत्र गोदावरी विमलवारि कृताभिषेक श्रीवल्लभेन्द्र चरणौ शरणं व्रजामः। प्रातः प्रपन्न जगती जन पूज्यमानम् भक्तानुकूलवरदं भयनाशकं च आखण्डलादिसुरसेव्यमनन्तशक्तिं श्रीपादवल्लभ विभो शरणं व्रजामः। यस्मात् समस्तभुवनं भवति प्रसन्नम् यस्माद् विनाशमुपयान्ति भयानुतापाः यस्माच्च भूतनिवः विलयं न यान्ति तं वल्लभं शरणतां हि व्रजाम नित्यम्। श्रीपादवल्लभ गुरो भवतोऽवताराः अष्टद्वयात्मकतया च प्रसिद्धभूताः तैश्च प्रभूतमहिमा जनमोक्षमार्गः सौलभ्यतामुपगत शरणं व्रजामः। भक्तावनाय सुलभाश्रित पारिजात हे लोकदेशिक दयारसपूर्णचन्द्र श्रीपार्वतीश्वर समातृत सुप्रकाश श्रीपादवल्लभ विभो शरणं व्रजामः। शम्भुश्च केशव इति द्विविधो न देवः अद्वैतमेव न हि तत्र विचारणैव इत्येकहस्तरुहमेव समुन्नमय्य राज्ञे प्रबोधितवतं शरणं व्रजामः। श्रीपादवल्लभ इति प्रथितोऽहमम्ब सर्वा स्त्रियस्तु सुमती सममातृदेव्यः अन्तः स्थितात्मनि पवित्रदृढाभिसन्धिः इत्युक्तवाक्यसरणिं शरणं व्रजामः।
श्रीवल्लभाय देवाय मङ्गलायतमूर्तये मङ्गलानां निवासाय दत्तात्रेयाय मङ्गलम् अवधूतस्वरूपाय सृष्टिसङ्कल्पशक्तये परब्रह्मस्वरूपाय वल्लभायास्तु मङ्गलम् स्त्रीत्वसम्भाविनां पुंस्त्वं स्त्रीत्वं पुरुषभाविनां प्रदर्श्यानन्दतत्त्वं हि दर्शितायास्तु मङ्गलम् सृष्ट्यां कणे कणे त्वं भोः प्रजानां पितरौ भवान् दयातरङ्गितः हृदे दत्तात्रेयाय मङ्गलम् देवता यक्षगन्धर्वाः योगिनो अदृश्यशक्तयः त्वद्दर्शनाय निरताः तुभ्यं वल्लभमङ्गलम् ब्रह्माण्डान्तर्निवासाय सर्वतेजस्वरूपिणे श्रीमङ्कराय देवाय वल्लभायास्तु मङ्गलम् योगविज्ञाननिधये विश्वकर्त्रे हिताय च नारायणस्वरूपाय दत्तात्रेयाय मङ्गलम् दयातरङ्गिणी धारा शीतलायस्य दृष्टयः विश्वान्तरालव्यापिन्यः तस्मै पूज्याय मङ्गलम् धर्मसंस्थापनार्थाय कलिगर्वनिवारिणे भक्ताभयप्रदात्रे च दत्तात्रेयाय मङ्गलम् हृदि वात्सल्यपूर्णाय क्षेमदायकमूर्तये सौन्दर्यपरिपूर्णाय वल्लभायास्तु मङ्गलम् मङ्गलाशासनपरैः शङ्करार्य पुरोगमैः सर्वैश्च विद्यारण्याद्यैः सत्कृतायास्तु मङ्गलम् श्रीपाद श्रीवल्लभः शरणं भवतु लोकाः समस्ताः सुखिनो भवन्तु श्रीपाद श्रीवल्लभः शरणं भवतु लोकाः समस्ताः सुखिनो भवन्तु श्रीपाद श्रीवल्लभः शरणं भवतु लोकाः समस्ताः सुखिनो भवन्तु।